सर्वालङ्कारयुक्तां सरलपदयुतां साधुवृत्तां सुवर्णाम् सद्भिः संस्तूयमानां सरसगुणयुतां लक्षितां लक्षणाढ्याम् उद्यद्भूषाविशेषाम् उपगतविनयां द्योतमानार्थरेखाम् कल्याणीं देव गौरीप्रिय मम कविता कन्यकां त्वं गृहाण। सर्वालङ्कारयुक्तां सरलपदयुतां साधुवृत्तां सुवर्णाम् सद्भिः संस्तूयमानां सरसगुणयुतां लक्षितां लक्षणाढ्याम् उद्यद्भूषाविशेषाम् उपगतविनयां द्योतमानार्थरेखाम् कल्याणीं देव गौरीप्रिय मम कविता कन्यकां त्वं गृहाण। सर्वालङ्कारयुक्तां सरलपदयुतां साधुवृत्तां सुवर्णाम् सद्भिः संस्तूयमानां सरसगुणयुतां लक्षितां लक्षणाढ्याम् उद्यद्भूषाविशेषाम् उपगतविनयां द्योतमानार्थरेखाम् कल्याणीं देव गौरीप्रिय मम कविता कन्यकां त्वं गृहाण। सर्वालङ्कारयुक्तां सरलपदयुतां साधुवृत्तां सुवर्णाम् सद्भिः संस्तूयमानां सरसगुणयुतां लक्षितां लक्षणाढ्याम् उद्यद्भूषाविशेषाम् उपगतविनयां द्योतमानार्थरेखाम् कल्याणीं देव गौरीप्रिय मम कविता कन्यकां त्वं गृहाण। सर्वालङ्कारयुक्तां सरलपदयुतां साधुवृत्तां सुवर्णाम् सद्भिः संस्तूयमानां सरसगुणयुतां लक्षितां लक्षणाढ्याम् उद्यद्भूषाविशेषाम् उपगतविनयां द्योतमानार्थरेखाम् कल्याणीं देव गौरीप्रिय। मम कविता कन्यकां त्वं गृहाण। सर्वालङ्कारयुक्तां सरलपदयुतां साधुवृत्तां सुवर्णां सद्भिः संस्तूयमानां सरसगुणयुतां लक्षितां लक्षणाढ्याम् उद्यद्भूषाविशेषाम् उपगतविनयां द्योतमानार्थरेखां कल्याणीं देव गौरीप्रिय मम कविता कन्यकां त्वं गृहाण। सर्वालङ्कारयुक्तां सरलपदयुतां साधुवृत्तां सुवर्णां सद्भिः संस्तूयमानां सरसगुणयुतां लक्षितां लक्षणाढ्याम् उद्यद्भूषाविशेषाम् उपगतविनयां द्योतमानार्थरेखां कल्याणीं देव गौरीप्रिय मम कविता कन्यकां त्वं गृहाण। सर्वालङ्कारयुक्तां सरलपदयुतां साधुवृत्तां सुवर्णां सद्भिः संस्तूयमानां सरसगुणयुतां लक्षितां लक्षणाढ्याम् उद्यद्भूषाविशेषाम् उपगतविनयां द्योतमानार्थरेखां कल्याणीं देव गौरीप्रिय मम कविता कन्यकां त्वं गृहाण। सर्वालङ्कारयुक्तां सरलपदयुतां साधुवृत्तां सुवर्णां सद्भिः संस्तूयमानां सरसगुणयुतां लक्षितां लक्षणाढ्याम् उद्यद्भूषाविशेषाम् उपगतविनयां द्योतमानार्थरेखां कल्याणीं देव गौरीप्रिय मम कविता कन्यकां त्वं गृहाण। सर्वालङ्कारयुक्तां सरलपदयुतां साधुवृत्तां सुवर्णां सद्भिः संस्तूयमानां सरसगुणयुतां लक्षितां लक्षणाढ्याम् उद्यद्भूषाविशेषाम् उपगतविनयां द्योतमानार्थरेखां कल्याणीं देव गौरीप्रिय मम कविताकन्यकां त्वं गृहाण। सर्वालङ्कारयुक्तां सरलपदयुतां साधुवृत्तां सुवर्णां सद्भिः संस्तूयमानां सरसगुणयुतां लक्षितां लक्षणाढ्याम् उद्यद्भूषाविशेषाम् उपगतविनयां द्योतमानार्थरेखां कल्याणीं देव गौरीप्रिय मम कविताकन्यकां त्वं गृहाण।